धर्मगुप् धर्मगुप् धर्मकृत् धर्मकृत् धर्मी धर्मी धर्मगुप् धर्मगुप् धर्मकृत् धर्मकृत् धर्मी धर्मी सदसत् सदसत् क्षरम् क्षरम् अक्षरम् अक्षरम् सदसत् सदसत् क्षरमक्षरम् क्षरमक्षरम् अविज्ञाता अविज्ञाता सहस्रांशु सहस्रांशु अविज्ञाता अविज्ञाता सहस्रांशु सहस्रांशु विधाता विधाता कृतलक्षणः कृतलक्षणः विधाता विधाता कृतलक्षणः कृतलक्षणः गभस्ति गभस्ति नेमि नेमि सत्वस्थ सत्वस्थ गभस्ति गभस्ति नेमि देवी सत्वस्थ सत्वस्थ सिंहो सिंहो भूत भूत महेश्वरः महेश्वरः सिंहो सिंहो भूत भूत महेश्वरः महेश्वरः आदिदेवो आदिदेवो महादेवो महादेवो आदिदेवो आदिदेवो महादेवो महादेवो देवेशो देवेशो देवभृत् देवभृत् गुरुः गुरुः देवेशो देवेशो देवभृत् देवभृत् गुरुः गुरुः धर्मगुप् धर्मकृत् धर्मी धर्मगुप्त धर्मकृत् धर्मी सदसत् क्षरमक्षरम् सदसत् क्षरमक्षरम् अविज्ञाता सहस्रांशु अविज्ञाता सहस्रांशु विधाता कृतलक्षणः विधाता कृतलक्षणः गभस्ति नेमि सत्वस्थ गभस्ति देवी सत्वस्थ सिंहो भूतमहेश्वरः सिंहो भूत महेश्वरः आदिदेवो महादेवो आदिदेवो महादेवो देवेशो देवभृत् गुरुः देवेशो देवभृत् गुरुः धर्मगुप् धर्मकृत् धर्मी धर्मगुप्त धर्मकृत् धर्मी सदसत् क्षरमक्षरम् सदसक्षरमक्षरम् अविज्ञाता सहस्रांशु अविज्ञाता सहस्रांशु विधाता कृतलक्षणः विधाता कृतलक्षणः गभस्ति नेमि सत्वस्थ गभस्ति देवी सत्वस्थ सिंहो भूतमहेश्वरः सिंहो भूत महेश्वरः आदिदेवो महादेवो आदिदेवो महादेवो देवेशो देवभृत् गुरुः देवेशो देवभृत् गुरुः